येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदी। गत वर्गे वयम् अभिरभागे इति सूत्रपर्यन्तं दृष्टवन्तः। भागवर्जे लक्षणादौ अभिः उक्तसंज्ञः स्यात् इति तस्य विवरणमपि कृतम्। तत्र पदप्रयोजनं पदकृत्यं तत्र दर्शितम्। अभागे इति किम् इति तस्य उत्तरमपि तत्र प्रत्युदाहरणमपि तत्र दर्शितम्। यदत्र ममाभिष्यात् तद्दीयताम् इति। अर्थात तत्र भागार्थे अभि इत्यव्ययस्य प्रयोगः, तस्मात् तस्य कर्मप्रोचनीय संज्ञा न भवति। अभिरभागे इति अभागे ग्रहणेन, अभागशब्दग्रहणेन, तस्मात् कर्मप्रोचनीय संज्ञा नास्ति इति कृत्वा उपसर्गसंज्ञा भवति। उपसर्गसंज्ञा भवति तस्मात् उपसर्ग प्रादुर्भ्याम् अस्तिर्यच् परः इति सूत्रेण तत्र किं सकारस्य स्थाने तत्र षकारः मूर्धन्यादेशः षत्वं भूत्वा तत्र ममाभिष्यात् तद्दीयताम् इति तत्र प्रत्युदाहरणम् उक्तम्। एतावदुक्त्वा वयं पुनः अग्रे गच्छामः। अधिपरी अनर्थकौ इति अग्रिमं सूत्रम्। अधिपरी इति तत्र अव्ययद्वयं निपातद्वयं किं किम् अस्ति? अधि अनन्तरं परि इति द्वयमस्ति। तत्र पश्यामः वयं तत्र सूत्रविवरणम्। अधि च परि च किं किमस्ति? अधिश्च परिश्च एतदस्ति सूत्रम्। अधिश्च परिश्च तयोः इतरेतरयोग द्वन्द्वः तत्र अधिपरी इति अस्ति। अधिपरी इति किमस्ति? प्रथमा द्विवचनम्। अनर्थकौ इति अस्ति। न विद्यते अर्थः ययोः, न विद्यते अर्थः ययोः इति अनर्थकौ इति शब्दः। न विद्यते अर्थः ययोः इति तौ अनर्थकौ इति बहुव्रीहिसमासः। तर्हि अनर्थकौ अधिपरी इति भवति। प्रथमाद्विवचनं विशेषणविशेष्यम्। अधिपरी इत्यस्य विशेषणमस्ति अनर्थकौ इति। अनर्थकौ अधिपरी अर्थात् यस्य अधि इत्यस्य अनन्तरं परि इत्यस्य च यत्र प्रयोगः भवति तत्र तयोः अव्यययोः कोऽपि विशेषार्थः नास्ति चेत् इति। अर्थात् एतौ द्वौ शब्दौ अव्ययौ केनापि क्रियापदेन सह भवति, धातुना सह भवति। तर्हि धात्वर्थात् सामान्यतः किं भवति? एवम् उपसर्गः इत्यादीनां योगे सामान्यतः अर्थे भेदः भवति। यदि अर्थे भेदः नास्ति तर्हि तादृशसन्दर्भे तत्र किं भवति? एतयोः द्वयोः अव्ययोः कर्मप्रवचनीयसंज्ञा भवति। अनर्थकौ अधिपरी इति अव्ययौ तत्र किं भवति? कर्मप्रवचनीयसंज्ञौ स्तः इति तस्य उक्तसंज्ञौ स्तः इति उक्तमत्र। यदा पश्यतु, अधिपरी शब्दौ अनर्थकौ अनर्थान्तरवाचिनौ कर्मप्रवचनीयसंज्ञौ भवतः इति अस्ति। अर्थात् तस्य विशेषः कोऽपि अर्थः नास्ति, कोई अर्थान्तरं न नयति।
यदा धातोः यः अर्थः भवति स एव अर्थः भवति। यदा आगच्छति इति अस्ति तेन सह अधि इति योजयति तर्हि अध्यागच्छति इति भवति। आगच्छति इत्यस्य शब्दार्थः अनन्तरम् अध्यागच्छति इत्यस्य च तयोर्मध्ये कोऽपि भेदः नास्ति, समानः अर्थः। तर्हि अध्यागच्छति इत्यत्र यः अधि इति शब्दः अस्ति तस्य विशेषार्थः नास्ति इति कृत्वा अथवा अनर्थ न अर्थान्तरवाची अस्ति इति कृत्वा अनर्थकौ इत्यस्य कः अर्थः? अनर्थकौ इत्युक्ते न अर्थान्तरवाची इत्यर्थः। इत्युक्ते यः धातोः यः अर्थः अस्ति तम् अर्थं विहाय अन्यम् अर्थं न बोधयति इति कृत्वा अथवा अन्य अर्थस्य वाचकत्वं तस्मिन् नास्ति इति कृत्वा तत्र किं भवति? तस्य तादृशसन्दर्भे अधि अनन्तरं परि इत्यनयोः किं भवति? तत्र कर्मप्रवचनीयसंज्ञा भवति इति तस्य सूत्रस्य अर्थः। तदेव सिद्धान्तकौमुद्यामपि उक्तसंज्ञौ स्तः इति उक्तम्। उक्तसंज्ञौ इति पूर्वोक्तसंज्ञौ इति तत्र कर्मप्रवचनीयसंज्ञौ भवतः इत्यर्थः। सरलं सूत्रमस्ति तत्र पश्यतु अत्र उक्तसंज्ञौ स्तः इति तत्र अस्ति। उक्तसंज्ञौ स्तः कुतः अध्यागच्छति, कुतः अध्यागच्छति इति प्रश्नः। तत्र एवम् एकं वाक्यं दत्तं, तत्र एक प्रश्नवाचकं वाक्यमस्ति। कुतः पर्यागच्छति इति तत्र उभयमपि अस्ति। तर्हि अध्यागच्छति अत्र कारकविषयः नास्ति, तेन कारणेन तत्र किं नास्ति, तत्र द्वितीयविषयः तु नास्ति एव। द्वितीय कर्मप्रयोजनीयसंज्ञा अस्ति, कर्मप्रयोजनीयसंज्ञा अस्ति चेदपि तत्र द्वितीयविभक्तिविषयः नास्ति। तत्र सन्दर्भे आगतमस्ति इति कृत्वा आचार्येण तत्र प्रतिपादितं। तर्हि पुनः कर्मप्रयोजनीयसंज्ञाविधानेन कः लाभः इत्युक्ते कर्मप्रयोजनीयसंज्ञाविधानेन एषः लाभः एतस्य गतिसंज्ञा न भवति। कर्मप्रयोजनीयसंज्ञा इति गतिसंज्ञा अनन्तरम् उपसर्गसंज्ञा अपवादः। तस्मात् कः लाभः, कः प्रयोजनं किम्? एतस्य गतिसंज्ञाबाधात्, अर्थात् गतिसंज्ञायाः बाधा भवति कर्मप्रवचनीयसंज्ञया। तस्मात् गतिर्गतौ इति सूत्रेण विधीयमानः निघातः अनुदात्तः तत्र न भवति, निघातस्वरः तत्र न भवति इति आशयः। गतिर्गतौ इति सूत्रमस्ति। एतत् सूत्रम् अत्र अस्ति। गतिर्गतौ इति तत्र एकं स्वरविधायकं सूत्रमस्ति। स्वरविधायकं सूत्रमस्ति, तेन तत्र अनुदात्तः निघातस्वरः नाम अनुदात्तः। निघातस्वरः इति अनुदात्तः। गतिः गतौ परतः अनुदात्तो भवति इति तत्र स्वरविधायकं सूत्रम्, अनुदात्तस्वरविधायकं सूत्रं। यत्र गतिसंज्ञा अस्ति, यदा पश्यतु अत्र अभ्युद्धरति, समुदानयति इत्यादि उदाहरणानि तत्र दत्तानि सन्ति। अत्र सर्वत्र गतिसंज्ञकाः सन्ति एते उपसेते, तस्मात् तत्र अनुदात्तविधिः भवति। अत्र कर्मप्रवचनीयसंज्ञया तत्र किं भवति? गतिसंज्ञायाः बाधा भवति। बाधा भवति इति कृत्वा अत्र किं न भवति? अत्र निखातस्वरः न भवति, इत्युक्ते अनुदात्तस्वरः न भवति इति एतस्य आशयः। तत्र तावदेव अस्ति। एतत् सरलं सूत्रं, लघुसूत्रमस्ति। तावदेव। तदा वयम् अग्रे गच्छामः। एतावदेव विवरणं तस्य पर्याप्तं। तत्र कुतः पर्यागच्छति इति आङ्गपूर्वकगमुधातुः अस्ति, तस्य पुनः परि इति भवति, पर्यागच्छति इति भवति। तद् भवन्तः जानन्ति। अग्रिमं सूत्रमस्ति सुः पूजायाम् इति अग्रिमं सूत्रं तत्र अस्ति। अग्रिमसूत्रं सुः पूजायाम्। तत्र सुः पूजायाम् इत्यत्र पदद्वयम्। सुः पूजायाम् इति पदद्वयं द्विपदं सूत्रं। तत्र द्विपदं सूत्रं भवति। सुः पूजायाम् इति, सुः इति प्रथमा एकवचनं, पूजायाम् इति सप्तमी एकवचनं, पूजार्थे इत्यर्थः। सुप्रथमान्तमस्ति। यथा अत्रापि एवमस्ति, कर्मप्रवचनीय इति अनुवर्तते।
तत्र किमस्ति सु इति अव्ययं, सु इति शब्दः, सु इति अव्ययं, तस्य कर्मप्रवचनीयसंज्ञाविधायकं सूत्रमेतत्। तत्र किमस्ति सु इत्यस्य कर्मप्रवचनीयसंज्ञा भवति कदा कस्मिन् अर्थे पूजायां, यत्र पूजार्थः यत्र भवति, यत्र पूजार्थः इत्युक्ते प्रशंसनीयार्थे इत्यर्थः। प्रशंसनीये अर्थे पूजार्थे तत्र सु इत्यस्य किं भवति, पश्यतु अत्र सुपूजायां मनोरमा सुपूजायां कर्मप्रवचनीय इति शेषः तत्र तावदेव अस्ति। तत्र सु इत्यस्य पूजार्थे प्रशंसनीयार्थे वर्तमाने सति सुशब्दस्य कर्मप्रवचनीयसंज्ञा भवति इति तस्य सूत्रार्थः। तावदेव तत्र विवरणमस्ति, अन्यत् विशेषतया तत्र विवरणं किमपि नास्ति। काशिका सुशब्दः पूजायाम् अर्थे कर्मप्रवचनीयसंज्ञो भवति इति अस्ति। पूजार्थे यदा कस्यापि पूजार्थं तथा प्रशंसां करोति तर्हि तादृशसन्दर्भे यदा अत्र सूत्रार्थः सिद्धान्तकौमुद्यां विशेषतया सूत्रार्थः न दत्तः अस्ति, सूत्रार्थः स्पष्टः इति कृत्वा तस्मात् केवलम् उदाहरणं दत्तमस्ति। तत्र सुसिक्तं सुस्तुतम् इति उदाहरणद्वयं दत्तमस्ति। सुष्ठु स्तुतम् इत्यर्थे प्रशंसा अस्ति, तत्र सुस्तुतम् इति अस्ति। तत्र उदाहरणं पश्यतु। तत्र सोः कर्मप्रवचनीयत्वे प्रयोजनमाह। अत्र यदा एतस्य सु इत्यस्य कथं भवति, सुसिक्तं तत्र सुस्तुतम् इति उदाहरणद्वयं। तत्र सुसिक्तम् इत्यस्य कः अर्थः, सम्यक् सेचनं कृतवान् इत्यर्थः। भवता सुसिक्तम् इति वक्तुं शक्यते पूर्णं वाक्यं। भवता सुसिक्तम् इत्युक्ते भवता सम्यक् सेचनं कृतवान्, भवान् सम्यक् सेचनं कृतवान् अथवा भवता सम्यक् सेचनं कृतम् इति सुसिक्तम् इत्यस्य अर्थः। तत्र एवमस्ति, तस्मिन् अर्थे सु इति अस्मिन् वाक्ये तत्र किमस्ति, अस्मिन् वाक्ये प्रशंसायामस्ति अथवा पूजायामस्ति। पूजायामस्ति इति कृत्वा तस्मात् तत्र किं भवति, कर्मप्रवचनीयसंज्ञा भवति। तर्हि सुसिक्तम् इति भवति। तर्हि अत्रापि विषयः द्वितीयः विषयः तु नास्ति, अत्रापि द्वितीयः विषयः तु तत्र नास्ति। अत्र किमस्ति, अत्र प्रयोजनं किमस्ति इति चेत् कर्मप्रवचनीयसंज्ञाकरणेन अत्र किं प्रयोजनमस्ति इत्युक्ते अनुपसर्गत्वात् न शः इति उक्तं। तत्र सूत्रं पश्यतु, तत्र उक्तम् अनुपसर्गत्वात् न श इति। तत्र पश्यतु, तत्र पूजायां किम् इति अनुपसर्गत्वात् न शः प्रयोजनं प्रतिपादयति। अत्र द्वितीयः विषयः तु नास्ति एव। तर्हि एतेन विधानेन कर्मप्रवचनीयसंज्ञा विधानेन कः लाभः, किं प्रयोजनम् इति चेत् तत्र सुसिक्तम् इति स्थिते अत्र सु इति उपसर्गः अथवा गति तत्र भवति, गतिसंज्ञा भवति। परन्तु अनेन सूत्रेण सु इत्यस्य कर्मप्रवचनीयसंज्ञा विधानेन सु इति अव्ययस्य उपसर्गसंज्ञा न भवति, उपसर्गसंज्ञा न भवति। तस्मात् एषः अनुपसर्गः भवति। अनुपसर्गत्वात् अर्थात् अत्र सु इत्यस्य अनुपसर्गत्वम् अर्थात् उपसर्गसंज्ञा नास्ति इति कारणेन किं न भवति, तत्र यदि उपसर्गसंज्ञा एतस्य भवति तर्हि पूर्वम् अस्माभिः सूत्रं दृष्टमासीत्। उपसर्गात् सुनोति, सुवति, स्यति, स्तौति, स्तोपति इत्यादि सूत्रमस्ति। इतः पूर्वम् अस्माभिः तत् सूत्रं दृष्टं। तेन सूत्रेण अत्र किं भवितुमर्हति, सिक्तम् इत्यस्य सकारस्य मूर्धन्यादेशः षत्वं तत्र भवितुमर्हति स्म। तत् न भवति अनेन। तत्र पश्यतु, तत्र सुसिक्तम् इत्यत्र सु अनन्तरं सिक्तम् इति भिन्नमेव तत्र तिष्ठति। तत्र सकारः एव भवति, षत्वं न भवति कर्मप्रवचनीयसंज्ञा विधानेन। द्वितीयः विषयः, सुसिक्तम् इत्यत्र भवन्तः पश्यन्तु, तत्र पृथक् लिखितमस्ति। अत्र उपसर्गसंज्ञा नास्ति इति कृत्वा तत्र संहिता अपि अनिवार्या नास्ति। अन्यथा संहिता अनिवार्या भवति। सुसिक्तम् इति एकं पदमेव भवति, तत् सु
एतयोः द्वयोः मध्ये एतद् इत्युक्ते भेदः न भवति स्म, तत्र संहिता भवति स्म। अत्र उपसर्गत्वं नास्ति, कर्मप्रयोजनीयत्वम् अस्ति इति कृत्वा तत्र नित्यं धातु उपसर्गयोः इति संहिता नित्यं संहिता कार्या धातु नित्यं तत्र नास्ति, तत्र नियमः नास्ति। तेन कारणेन एव एतद् भिन्नं भिन्नं दृश्यते। एवमेव अपरम् उदाहरणमस्ति सुस्तुतम् इति अपरम् उदाहरणं। सुस्तुतं तत्रापि एवमस्ति, भवता सुष्ठु स्तुतम् इति। भवान् किं कृतवान् इति, भवान् सम्यक् उत्तमरीत्या पाठं स्तुतिपाठं कृतवान् इति आशयः तत्र। सुस्तुतं, भवता सुस्तुतम् इति अस्ति वाक्यं पूर्णं। तर्हि तत्रापि एवमेव, सु इत्यस्य कर्मप्रवचनीयसंज्ञा, कर्मप्रवचनीयसंज्ञा कारणेन तस्य उपसर्गसंज्ञा नास्ति। उपसर्गसंज्ञा नास्ति इति कृत्वा तस्य सकारस्य, स्तुतम् इत्यस्य सकारस्य षत्वं न भवति इति एतदस्ति। एतदस्ति। तर्हि अत्र पूजायाम् इति किम् इति प्रश्नः। तत्र पूजायाम् इति अस्ति, अर्थात् दलप्रयोजनं पदकृत्यं दर्शयति। पूजायाम् इति अस्ति, तत् किमर्थम् इति अस्ति। यत्र पूजार्थः सु इति शब्दः केवलं पूजार्थे भवति इति नास्ति, कुत्रचित् एवं भवति, तत्र किञ्चित् निन्दार्थे वा प्रशंसां विहाय अन्येषु अर्थेषु अपि तत्र भवति। तस्य एकं प्रत्युदाहरणं तत्र दत्तमस्ति, सुषिक्तं किं स्यात् तव अत्र इति। अत्र निन्दा अस्ति एकया दृष्ट्या। तत्र सुषिक्तं किं स्यात् तव अत्र इति एकं वाक्यम्। अत्र किमस्ति इत्युक्ते सुसिक्तमित्येव, परन्तु सकारस्य षकारः अभवत्। अत्र कर्मप्रयोजनीयसंज्ञा नास्ति, उपसर्गसंज्ञा अस्ति। तस्मिन् वाक्ये सुषिक्तम् इति पदे सु इति प्रशंसायां नास्ति। तस्य आशयः कः अस्ति इत्युक्ते, तत्र भवान् तु सम्यक् सेचनं कृतवान्, परन्तु भवते किं प्रयोजनम् इति निन्दा अस्ति। सुषिक्तं किं, सुषिक्तं किं स्यात् तव अत्र। भवान् प्रातःकालतः सायङ्कालपर्यन्तम् अत्र सम्यक् सेचनं कुर्वन् अस्ति, परन्तु अन्ततो गत्वा भवते कः लाभः, भवान् निष्फलं कार्यं करोति इति तस्य आशयः। सुषिक्तं किं स्यात् तव अत्र इति तत्र तस्य एषः अर्थः भवति। तत्र किमस्ति, पश्यतु, एकं भिन्न तद् कस्मिन् भावे एकैकस्य एकाएकभावना। बालमनोरमाकारस्य कथं भवति पश्यतु, त्वया सम्यक् सिक्तं, किन्तु अत्र अस्मिन् सुसेके कृते सति सेक्तुः तव किं न किञ्चिदपि इत्यर्थः इति बालमनोरमायां तस्य वाक्यस्य अर्थः उक्तः। प्रथमं पश्यतु, त्वया सम्यक् कृतं, सम्यक् सिक्तं, सुसिक्तं, किन्तु अत्र अस्मिन् सुसेके कृते सति सेक्तुः तव, भवान् सेचनकर्ता, भवते किं न किञ्चिदपि इत्यर्थः। अत्र क्षेपोऽयमिति, अत्र निन्दा अत्र गम्यते इत्यर्थः। अर्थात् सेकक्रियाकर्तुः पूज्यत्वे गम्ये एव अत्र कर्मप्रवचनीयत्वं। यदा यः सेचनं करोति तस्य पूजा अस्ति चेत् किं भवति, कर्मप्रवचनीयसंज्ञा। पूजार्थः अस्ति चेत्, यदि पूजार्थः नास्ति, निन्दा अस्ति, भवन्तः यदा सम्यक् इत्यादिकं पश्यतु, तत्र तस्य प्रयोगे कथं भवति, प्रयोगे शब्दस्य महत्त्वं नास्ति, शब्दस्य किञ्चित् अस्ति, नास्ति इति न, परन्तु तस्य काकु इति किञ्चित् अस्ति। काकु इत्युक्ते तत्र उच्चारणस्य किञ्चित् स्टैल् इति, स्टैल् आफ् किं वदति, तत्र प्रोनौन्सियेशन्, तद् तेन किं भवति इत्युक्ते तत्र अर्थः भिन्नः। यदा एकं दृष्ट्वा ओ भवता सम्यक् कृतम् इति अपि वक्तुं शक्यते, भवता सम्यक् कृतम् इत्यपि वक्तुं शक्यते। उभयत्र भेदः अस्ति। प्रथम सम्यक् कृतम् इति सम्यक् आनन्दः, द्वितीयं भवता सम्यक् कृतम् इत्युक्ते भवान् सम्यक् मम कृते सम्यक् कृत्वा स्थापितवान् इत्यर्थः। इति उभयत्रापि सम्यक् तु सम्यक् एव अस्ति, परन्तु अर्थे भेदः अस्ति। साहित्ये अलङ्कारशास्त्रे काकु इत्युच्यते, एतस्य काकु इति भवति। काकु इति तत्र ध्वनिपरिवर्तनेन, तत्र उच्चारणे ध्वनिपरिवर्तनेन तत्र किं भवति, वैयाकरणानां ध्वनिः इति प्राकृतध्वनिः वैकृतध्वनिः इति यद् वयम् उच्चारणं कुर्मः, तस्य परिवर्तनेन तत्र अर्थभेदः भवति।
अर्थभेदः भवति। अत्र सुसिक्तं भवता इत्यपि वक्तुं शक्यते, सुशिक्तं भवता किं तव अत्र इत्यपि वक्तुं शक्यते। तत्र द्वितीये तु प्रथमे तु पूजा अस्ति, द्वितीये तु निन्दा अस्ति इति। यत्र पूजार्थः भवति तत्र किं भवति, कर्मप्रवचनीयसंज्ञा भवति सुः पूजायाम् इति। यत्र यत्र निन्दा भवति, क्षेपः भवति, तत्र तु कर्मप्रवचनीयसंज्ञा न भवति, उपसर्गसंज्ञा भवति। तस्मात् उपसर्गात् सुनोति सुवति इति सूत्रेण तत्र सकारस्य षत्वं भवति। सुषिक्तम् इति अत्र दृश्यते, पश्यतु। सुषिक्तम् इति सकारस्य स्थाने षकारादेशः भवति। सुषिक्तम् इति तत्र भवति। तदेव अत्र उक्तं। तदभावात् पश्यतु, एकक्रियाकर्तुः पूज्यत्वे गम्ये एव अत्र, पूज्यत्वे गम्ये एव अत्र कर्मप्रवचनीयत्वं। तदभावात् उपसर्गात् सुनोति इति षत्वम् इति भावः। केचन एकं किञ्चित् एतस्य विवरणं तावदेव। तदभावात् उपसर्गात् सुनोति सुवति इति षत्वम् इति भावः। यदा मम यदा कदाचित् मम वर्गसमाप्त्यनन्तरं शान्तिमन्त्रात् पूर्वमेव केचन गच्छन्ति, मम एकं निवेदनमस्ति। यदा वयं सिनेमां द्रष्टुं गच्छामः तर्हि सामान्यतः सिनेमायाः आरम्भतः द्रष्टव्यम् इति अस्ति, अन्यथा कथावगमनं न भवति। तस्मात् ये विलम्बेन वर्गम् आगच्छन्ति तान् प्रति मम सूचना अस्ति, भवन्तः इण्टर्वल् अनन्तरं शो द्रष्टुं मा आगच्छन्तु। यदा कृपया 6:30 एव उपस्थिताः भवन्तु, अन्यथा एकं वा द्वयं सूत्रं भवतां श्रवणात् गच्छति इति एकं निवेदनं। कदाचित् भवताम् अन्ते वक्तुम् अहम् उपविशामि चेत् भवन्तः कदाचित् सर्वे निर्गच्छन्ति। तेन कारणेन किञ्चित् अलार्म् स्थापयतु गृहे, प्रातःकाले उत्तिष्ठतु 4:00 सार्धचतुर्वादने, किञ्चित् मार्निङ्ग् वाक् कृत्वा आगच्छतु। व्याकरणपठनाय उत्साहः अधिकः भवति, अन्यथा किञ्चित् व्यायामादिकं कृत्वा उपविशतु, तर्हि अवगमने सामर्थ्यम् इतोपि अधिकं भवति। अन्यथा साक्षात् निद्रातः उत्थाय उपविशति तर्हि सुषिक्तं किं तव अत्र स्यात् इति भवति। अस्तु, अग्रे गच्छामः। अग्रिमं सूत्रमस्ति अतिरतिक्रमणे च इति। अग्रिमं सूत्रं समानविषयः, विषयम् अनुसरति। इतोपि एकं सूत्रमस्ति, तेन सह इदं प्रकरणं समाप्तं भवति। कर्मप्रवचनीयस्य अभिपदार्थसम्भावना इति अग्रिमसूत्रेण सह अतिरतिक्रमणे च इति सूत्रं पश्यामः, सूत्रस्य विवरणं पश्यामः। तत्र अतिः इति अस्ति, अतिक्रमणे अनन्तरं च इति त्रिपदं सूत्रम्। अतिः, अतिक्रमणे च इति अस्ति। अतिः इति तत्र अव्ययशब्दः। अतिः इति तस्य कर्मप्रवचनीयसंज्ञा विधीयते। पूजायाम् इति पूर्वसूत्रात् अनुवर्तते च। चकारग्रहणेन, सूत्रे चकारग्रहणेन पूजायाम् इति अनुवर्तते, पूजायाम् इति अनुवर्तते। तर्हि अतिक्रमणार्थे पूजार्थे च, अर्थद्वयेपि, अतिक्रमणार्थे पूजार्थे च किं भवति, अति इत्यस्य कर्मप्रवचनीयसंज्ञा भवति इति तस्य वार्तिकस्य सूत्रस्य अर्थः। कस्मिन् कस्मिन् अर्थे, अतिक्रमणे अर्थे, अतिक्रमणार्थः, अतिक्रमणम् इति उल्लङ्घ्य गच्छति इत्यादि, उल्लङ्घनम् इति अर्थः अतिक्रमणम् इत्यस्य। अतिक्रमणे अर्थे, तदनन्तरं पुनः कस्मिन् अर्थे, पूजायां च अति इत्यस्य कर्मप्रवचनीयसंज्ञा भवति, कर्मप्रवचनीयसंज्ञा भवति इति सूत्रार्थः। संज्ञासूत्रं कर्मप्रवचनीयसंज्ञा विधानं भवति। संज्ञी अति इति अस्ति, संज्ञा कर्मप्रवचनीयम् इति, कर्मप्रवचनीय इति अस्ति। काशिका अतिशब्दः अतिक्रमणे चकारात् पूजायां च कर्मप्रवचनीयसंज्ञो भवति इति अस्ति। तत्र किमस्ति, अतिशब्दः अतिक्रमणे चकारात् पूजायां च कर्मप्रवचनीयसंज्ञो भवति। अतिक्रमणम् इत्यस्य विवरणं तत्र निष्पन्नेपि वस्तुनि क्रियाप्रवृत्तिः अतिक्रमणम् इति, किञ्चित् अधिकं करोति इत्यर्थः। यदा यदा किमपि निष्पन्नमस्ति तदनन्तरमपि पुनः क्रियाप्रवृत्तिः इति अतिक्रमणम् इति। यदा पुनः यः पराजितः भवति तस्य पुनः मारणम् इत्यादिकं तत्र अतिक्रमणम् इत्यत्र भवति। कारणं यदा आवश्यकमस्ति ततोपि अति इति अतिक्रमणम् इत्यर्थे भवति। तत्र भिन्न भिन्न विषय, भिन्न भिन्न सन्दर्भे भिन्न भिन्न अर्थे तस्य प्रयोगः अतिक्रमणम् इति, अधिकः, आधिक्यम् इत्यर्थः। तत्र
किमस्ति तत्र उदाहरणाय तत्र अतिदेवान् कृष्णः इति एकम् उदाहरणं तत्र दत्तमस्ति। अतिदेवान् कृष्णः अर्थात् कृष्णः देवेभ्यः किञ्चिदस्ति वाक्यस्य आशयः प्रपञ्चसंरक्षणविषये देवेभ्यः अधिकः कृष्णः इत्यर्थः। देवानां पूज्य इति वा इत्यर्थः। अत्र पूजनीयार्थे चेत् प्रपंच संरक्षण विषये देवेभ्यः कृष्णः पूज्यः अधिकः अस्ति, पूजायां प्रशंसायाम् अस्ति। तत्र देवान् अपेक्षया कृष्णस्य श्रेष्ठता अथवा अतिक्रम्य इति अतिक्रान्ततां दर्शयति। तत्र किमस्ति तत्र प्रपंच संरक्षण विषये देवेभ्यः अधिकः कृष्णः इति अर्थात् तत्र आधिक्यं दर्शयति तस्य अतिक्रमणम् इति तत्र विषयद्वयं तत्र अस्ति। आद्य तत्र प्रथमार्थे तु किमस्ति अतिक्रमणार्थे चेत् एवं भवति, अत्यादयः क्रान्ताद्यर्थे द्वितीयया इति कश्चन नियमः अस्ति। तस्मात् अति अनन्तरं देव इति तत्र अतिक्रान्तः देवान् इति अति इति अस्ति खलु। तर्हि अतिदेव इति तत्र तत् समासः भवितुम् अर्हति। कुगतिप्रातयः इति गतिसमासः तत्र भवितुम् अर्हति, कुगतिप्रातयः इति। परन्तु अनेन नियमेन केन नियमेन कर्मप्रयोजनीयसंज्ञा नियमेन तत्र किं न भवति, समासः न भवति इति एकं प्रयोजनम् अस्ति। अतिदेवान् कृष्णः, देवान् अतिक्रान्तः इति अस्ति खलु, देवान् अपि अपेक्षया अधिकः अस्ति कृष्णः इत्यर्थः। तर्हि अतिक्रमणार्थे अतिक्रान्तार्थे अस्ति। अतिक्रान्तार्थे भवति यदि अति भवति तर्हि तत्र समासे वार्तिकमस्ति किम्, अत्यादयः क्रान्त्याद्यर्थे द्वितीयया इति नियमः अस्ति, वार्तिकमस्ति। तेन वार्तिकेन अति अनन्तरं देव एतयोः द्वयोः मध्ये समासः भवितुम् अर्हति। अतिदेव इति खट्वामतिक्रान्तः अतिखट्वः इव, मालामतिक्रान्ता अतिमाला इव देवान् अतिक्रान्तः अतिदेव इति भवितुम् अर्हति। परन्तु तत्र किं भवति, अत्र कर्मप्रयोजनीयसंज्ञा अस्ति इति कृत्वा तत्र समासः न भवति इति एकं प्रयोजनं तत्र अस्ति। तावदेव तत्र वक्तव्यमस्ति। एतस्य पुनरेकवारं तत्र पश्यामः। तत्र किमस्ति, अतिक्रमणे पूजायां च अतिः कर्मप्रवचनीयसंज्ञः स्यात् इति सूत्रार्थः एवमस्ति। अतिक्रमणे पूजायां च अतिः कर्मप्रवचनीयसंज्ञः अतिदेवान् कृष्णः इति अस्ति। एतावदेव तस्य सूत्रस्य विवरणं कर्तव्यं। सरलं सूत्रम् उदाहरणमपि वयं दृष्टवन्तः यदा पूर्वोक्तप्रकारेण। अत्र प्रयोजनं किञ्चित् अधिकमस्ति, तदहम् उक्तवान्। तत्र विशेषप्रयोजनं द्वितीया तु अस्ति एव। अति इत्यनेन योगे तत्र किं भवति, तत्र द्वितीया कर्मप्रवचनीययुक्ते द्वितीया इति देवान् इति द्वितीया, तेन सह अत्यादयः क्रान्त्याद्यर्थे द्वितीयया इति सूत्रे इति वार्तिकेन विधीयमानः समासः तत्पुरुषसमासः अत्र न भवति इति प्रयोजनद्वयं तत्र अस्ति। एतत् भवन्तः नोट् कृत्वा स्थापयतु। तावदेव अस्ति एतस्य विवरणम्। अग्रे गच्छामः वयम्। इदानीम् अग्रिमं सूत्रम् अपिः पदार्थ संभावना अन्वसर्ग गर्हा समुच्चयेषु इति अग्रिमं सूत्रम्। कर्मप्रवचनीय संज्ञाविधायक अत्र यदा द्वितीया संदर्भे द्वितीया विभक्ति संदर्भे यानि सूत्राणि सन्ति तेषु अन्तिमं सूत्रम् एतत् अपि पदार्थ संभावनान्वसर्गगर्हा समुच्चयेषु। तर्हि तत्र एवमस्ति, अपि पदार्थ संभावना अन्वसर्ग गर्हा समुच्चयेषु विग्रहवाक्यं पश्यामः। द्विपदं सूत्रम् अपि अनन्तरं पदार्थ संभावना अन्वसर्ग गर्हा समुच्चयेषु इति अस्ति। तत्र किमस्ति, कथमस्ति, पदार्थश्च संभावनं च अन्वसर्गश्च गर्हा च समुच्चयश्च इति तत्र किं भवति, एतेषां शब्दानाम् इतरेतरयोगद्वन्द्वः, द्वन्द्वसमासः अत्र भवति। के शब्दाः सन्ति, पदार्थः, पदार्थश्च, संभावनं च, अन्वसर्गश्च, अनन्तरं गर्हा च, समुच्चयश्च
तेषाम् इतरेतरयोगद्वन्द्वः पदार्थसम्भावनान्वसर्गगर्ह समुच्चयः इति समुच्चयाः इति तेषु इति सप्तमी बहुवचनं पदार्थसम्भावनान्वसर्गगर्ह समुच्चयेषु इति। तत्र अपि इति शब्दः अस्ति। अपिः इति प्रथमा एकवचनं तत्र अस्ति। अव्ययमस्ति अपिः इति प्रथमान्तं तत्र पदार्थसम्भावना इत्यादि सप्तम्यन्तम् इति अस्ति। तर्हि एषु अर्थेषु केषु अर्थेषु पदार्थ संभावना अन्नवसर्ग गर्ह समुच्चयार्थेषु वर्तमानेषु अपि इत्यस्य कर्मप्रवचनीय संज्ञा भवति। अपि इत्यस्य कर्मप्रवचनीय संज्ञा विधायकं सूत्रमस्ति एतत्। तर्हि अत्र किञ्चित् दीर्घमस्ति सूत्रम्। एतस्य विवरणं किञ्चित् दीर्घमस्ति। अनन्तरं किञ्चित् ध्यानेन श्रोतव्यं च। विशेषतया प्रथमः अर्थः पदार्थः इत्यत्र तत्र किञ्चित् विशेषतया अस्माभिः चिन्तनीयमस्ति। तत्र एकैकस्य शब्दस्य अर्थं तु सन्दर्भानुसारमपि वक्तुं शक्नोमि, इदानीमपि वक्तुं शक्नोमि। पदार्थः इत्युक्ते अपि शब्दः पदार्थे प्रयुज्यते। पदार्थः इत्युक्ते किमस्ति? पदस्य अर्थः पदार्थः। पदस्य अर्थः पदार्थः। तत्र किमस्ति इत्युक्ते अत्र विशेषः नाम किमस्ति? वाक्येषु पदानि भवन्ति एव, तस्य अर्थाः अपि भवन्ति। परन्तु अत्र पदार्थे अपि शब्दः इत्यस्य कश्चन विशेषः अर्थः। कुत्रचित् कस्मिंश्चित् वाक्ये वाक्यार्थस्य स्पष्टतायै कस्यचित् अर्थस्य विशेषग्रहणं भवति शब्देन विना। शब्दः न स्यात्, शब्दः भवति, तत्र अर्थस्य ग्रहणं भवति। तत्सन्दर्भेन उदाहरणेन अहं प्रतिपादयामि। तत् यदा यथा सन्दर्भम् उदाहरणकालं भवति तत्र भवति। तर्हि अर्थस्य अध्याहारः भवति, कुत्रचित् अर्थ अध्याहारः भवति। स एव पदस्य अर्थः इति अत्र अस्ति। पदार्थः इत्युक्ते पदस्य अर्थः, अर्थात् वाक्ये अप्रयुक्तस्य शब्दस्य अर्थं यदि अपिशब्देन बोध्यते तर्हि तत्र पदार्थः इति उच्यते। तत्र अर्थात् अपिना अप्रयुक्तस्य शब्दस्य अर्थः बोध्यते। तर्हि तादृशसन्दर्भः पदार्थार्थे अभिशब्दस्य प्रयोगः इति प्रथमः विषयः। अहम् अत्यन्त सरलतया उक्तवान्, तस्य प्रयोगेण इतोपि स्पष्टं भवति। तर्हि पदस्य अर्थः पदार्थः वाक्ये साक्षात् शब्दप्रयोगेण विना कस्यचित् विशिष्टस्य अर्थस्य बोधनम् अपि इत्यनेन भवति। तर्हि तस्मिन् सन्दर्भे अपिशब्दस्य कर्मप्रवचनीय संज्ञा भवति इति प्रथमः विषयः। संभावना। संभावना इत्युक्ते किमस्ति? संभावनो नाम तत्र शक्त्युत्कर्षः। शक्त्युत्कर्षं दर्शयति। शक्त्युत्कर्षं तत्र एतत् सर्वं यदा भवन्तः काशिकायां द्रष्टुं शक्यते। पश्यतु, पदान्तरस्य अप्रयुज्यमानस्य पदान्तरस्य अर्थः पदार्थः। तत्र उदाहरणमस्ति सर्पिषोऽपि स्यात् इति। उदाहरणं तु अनन्तरम् अहं विवरणं करिष्यामि यदा तत्र उदाहरणसन्दर्भे। तत्र द्वितीयः विषयः अस्ति। कः विषयः? तत्र संभावना। संभावनो नाम किमस्ति? संभावनं नाम किं भवति? अधिकार्थवचनेन शक्तेः अप्रतिघाताविष्करणम् इति अर्थः। तत्र यदा तत्र एवमस्ति, किञ्चित् शक्त्युत्कर्षं दर्शयति इति। तत्र अप्रतिघातत्वं दर्शयति शक्तेः, तदस्ति तत्र संभावनम् इति। हिंदी भाषायां यदा वदति बड़ा चढ़ा कर बोलना इति, तदस्ति तत्र तस्य आशयः। संभावनं नाम तदस्ति। यदा भवन्तः जानन्ति उत्प्रेक्षा इति, संभावनं नाम एकया दृष्ट्या उत्प्रेक्षा अस्ति। किमर्थम्? उत्प्रेक्षा इति तद् उत्प्रेक्षालङ्कारः अस्ति खलु। यदा ये साहित्यं पठन्ति ते जानन्ति उत्प्रेक्षालङ्कारः। उत्प्रेक्षालङ्कारः नाम किमस्ति? संभावनं। रक्तौ तवाघ्री मृतलौ भुवि विक्षेपणात् ध्रुवम्
इति वदति तत्र उत्प्रेक्षालङ्कारे कोलयानन्ते बड़ा चढ़ाकर बोलना तदेव तस्य आशयः एषः तर्हि किञ्चित् अधिकमेव कथयति अर्थात् यदस्ति सामान्यं तदपेक्षया किञ्चित् अधिकमेव कथयति इति तादृशं बहु बहु उदाहरणानि तत्र अलङ्कारग्रन्थेषु तत्र द्रष्टुं शक्नुवन्ति सम्भावना यदि अपिशब्दः सम्भावनार्थे यदि भवति ततः तस्मिन् अर्थेपि तत्र किं भवति कर्मप्रवचनीयसंज्ञा भवति अन्वसर्गः अन्वसर्गः नाम कामचारानुज्ञा इत्यर्थः अन्वसर्गः कामचारानुज्ञा इत्युक्ते कामचारानुज्ञा इत्युक्ते किं वदामः एवमस्ति यदा इच्छापूर्वककार्यं कर्तुम् अनुमति यदि भवान् इच्छति चेत् करोतु न इच्छति चेत् मा करोतु इति अन्वसर्गः यदि भवान् इच्छति पठतु न इच्छति मा पठतु इति यदा कामचारानुज्ञा इत्युच्यते अनन्तरं गर्ह इत्युक्ते निन्दा गर्हार्थे निन्दा निन्दार्थे यदि भवति अपि इति प्रयोगः निन्दार्थे यदि क्रियते तत्रापि कर्मप्रवचनीयसंज्ञा भवति गर्ह इति निन्दा समुच्चयः समुच्चयः इति समूहः अनेकपदार्थानाम् एकत्रीकरणम् इति समुच्चयः अनेकपदार्थानां तत्र तत्र एकं समुच्चयः इति तत्र उच्यते समुच्चय इति अर्थः तु स्पष्टः अस्ति तत्र विशेषव्याख्यानस्य आवश्यकता नास्ति समुच्चयो नाम समूहः अथवा किं वदामः किम् अनेकपदार्थानां तत्र एकत्र भवनम् इति समुच्चयः इति अस्ति एवम् एतेषु अर्थेषु तत्र किं भवति अपिशब्दस्य प्रयोगः क्रियते तर्हि तस्य कर्मप्रवचनीयसंज्ञा भवति इति पदार्थे संभावने तत्र पश्यतु पदार्थे संभावने अन्वसर्गे गर्हायां समुच्चये च वर्तमानः अपि हि कर्मप्रवचनीयसंज्ञः भवति इति अस्ति पदार्थे संभावने अन्वसर्गे गर्हायां समुच्चये च वर्तमानः अपि हि कर्मप्रवचनीयसंज्ञः भवति इति तत्र सूत्रस्य अर्थः सूत्रार्थः स्पष्टः सूत्रार्थ उत्तरम् इदानीम् एकैकस्मिन् अर्थे अपिशब्दस्य प्रयोगः कथं भवति इत्यस्य एकैकम् उदाहरणमपि तत्र दत्तमस्ति तद्वयम् इदानीं पश्यामः तत्र सूत्रं पश्यामः एकवारं पश्यतु अपि पदार्थसंभावना इति सूत्रं येषु द्योत्येषु अपि हि उक्तसंज्ञः स्यात् इति अस्ति तत्र पदार्थ इत्यत्र पदार्थ इत्यस्मिन् विषये सर्पिषोऽपि स्यात् इति तत्र एकम् उदाहरणमस्ति सर्पिषोऽपि स्यात् इति अस्ति स्यात् इति तत्र संभावनायां लिङ् लकारः भवति असधातु असधातोः तत्र किं भवति लिङ् लकारे तत्र स्यात् इति तत्र रूपमस्ति विधिलिङ् सर्पिषोऽपि स्यात् इति वाक्यं सर्पिष् इत्युक्ते घृतम् इत्यर्थः सर्पिष् इति शब्दस्य घृतम् इत्यर्थः तत्र सन्दर्भः एवमस्ति सर्पिषोऽपि स्यात् इत्युक्ते तत्र एवमस्ति सामान्यतः भोजनकाले घृतस्य परिवेषणं भवति भोजनार्थं सर्वे उपविशन्ति तर्हि तत्र घृतस्य परिवेषणं भवति किमर्थं भोजने भोजने अन्नशुद्धिनिमित्तं घृतं परिवेषयति तत्र ओदनेन सह वा येन केनापि सह सूपेन सह वा तर्हि एवमस्ति कश्चन भोजनार्थम् उपविष्टः तस्मै घृतपरिवेषणकाले तस्मै किमस्ति अल्पं बिन्दुमात्रं तत्र परिवेषणम् अभवत् बिन्दुमात्रं परिवेषणं कृतम् इत्युक्ते पर्याप्तमात्रं घृतपरिवेषणं न जातं किञ्चित् दत्तम् ईषद् दत्तं तर्हि सः यः भोजनकर्ता भोक्ता यः उपविशति सः उपहासरूपेण कथयति सर्पिषोऽपि स्यात् इति वाक्यम् इति वाक्यस्य भावार्थः एवमस्ति इत्युक्ते तत्र सः वक्तुं किमिच्छति इत्युक्ते सर्पिषः न्यूनतां दर्शयितुम् इच्छति तत्र अर्थात् भोजनकाले परिवेशितघृतस्य
परिवेशितस्य घृतस्य बिन्दुमात्रमस्ति इति दर्शयितुम् इच्छति। अर्थात् यः यः परिवेषणं करोति तस्य उपरि उपहासः, ओ घृतमपि अस्ति इति, तत्र काकु अस्ति, पुनरपि काकु अस्ति, सर्पिषोऽपि स्यात् इति। अर्थात् किमस्ति, ओ भोजने घृतमपि अस्ति, घृतमपि अस्ति इत्युक्ते तत्र अपिशब्दस्य प्रशंसार्थः नास्ति। अपिशब्दस्य अर्थः एवं भवति, सर्पिषः अत्यधिकां न्यूनतां तत्र दर्शयति इति अस्ति। अर्थात् तत्र अति किं वदामः, अतिन्यूनतां दर्शयति इति आशयः। तत्र कथं दर्शयति इति विषये तस्य कथम् एतस्य विवरणमिति पश्यामः वयम्। इति सामान्यः तस्य वाक्यस्य अर्थः, सर्पिषोऽपि स्यात् इति। तर्हि अत्र एतस्मिन् विषये एकं वाक्यम् इतोपि उक्तम्। अत्र अपिशब्दः तत्र बिन्दुमात्रं दर्शयति। सः बिन्दु इति शब्दः तत्र अथवा न्यूनतार्थः अन्यशब्देन प्रतिपादितः नास्ति। अत्र केवलं तस्य अर्थः अपि इत्यनेन दृश्यते। कारणं तत्र घृतं न्यूनमस्ति इति वा, घृतस्य बिन्दुमात्रमस्ति इति वा इति किमपि तत्र तादृशपदानां प्रयोगः तत्र नास्ति। परन्तु न्यूनता इति पदस्य दौर्लभ्यम्, अर्थात् घृतदौर्लभ्यं, घृतदौर्लभ्यस्य कृते अत्र पदप्रयोगः नास्ति। परन्तु घृतदौर्लभ्यम् अस्ति इति अर्थः अपिशब्देन बोध्यते। रैट्, स्पष्टम् अभवत् खलु? दुर्लभतायाः कृते अत्र शब्दः अस्ति वा? नास्ति। अत्र सर्पिषः इति शब्दे दुर्लभत्वं न दर्शयति। अपि इति शब्दः अपि साक्षात् तथा नास्ति, स्यात् इत्यत्रापि नास्ति। तर्हि दौर्लभ्यम् अत्र अपि इत्यनेन तत्र बोध्यते। तस्मात् अपिशब्दः तत्र पदार्थे अस्ति। पदार्थे अस्ति इति कृत्वा तत्र किं भवति, अपिशब्दस्य कर्मप्रवचनीयसंज्ञा भवति। तर्हि कर्मप्रवचनीयसंज्ञा अपिशब्दस्य भवति, तर्हि कः लाभः, किं प्रयोजनम् इति? तर्हि तत्रापि कर्मप्रवचनीयसंज्ञाकरणेन अत्र उपसर्गसंज्ञा बाध्यते। उपसर्गसंज्ञायाः बाधा भवति। बाधा भवति इति कृत्वा अनुपसर्गत्वात् न शः। अपि प्लस् सा अपि स्यादित्यत्र तत्र सकारस्य किं न भवति, सकारस्य षत्वं न भवति। अपि स्यादित्यत्र सकारस्य षत्वं न भवति। केन? उपसर्ग प्रादुर्भ्याम् अस्तिर्यच् परः इति सूत्रम्। पूर्वमस्माभिः दृष्टं सूत्रमस्ति। किं सूत्रम्? उपसर्गात् उपसर्ग प्रादुर्भ्याम् अस्तिर्यच् परः इति सूत्रेण तत्र षत्वं भवितुमर्हति। तस्य षत्वस्य निवारणं भवति अनेन सूत्रेण। किं भवति? षत्वं न भवति। अत्र उपसर्गसंज्ञा अस्ति खलु, तत्र क्षम्यतां, कर्मप्रवचनीयसंज्ञा अस्ति खलु, तर्हि उपसर्गसंज्ञा न भवति। उपसर्गसंज्ञा न भवति इति कृत्वा अनुपसर्गत्वात् न शः इति षत्वं न भवति। तत्सूत्रं स्मरतु। उपसर्गप्रादुर्भ्याम् अस्तिर्यच् परः इति सूत्रेण तत्र षत्वं न भवति इति एतस्य सामान्यं विवरणम्। इतः परं यदस्ति तत् किञ्चित् विशिष्टं विवरणमस्ति। तत् किञ्चित् अस्माभिः किञ्चित् ध्यानेन द्रष्टव्यं भवति। तत्र इतोपि तत्र एतस्य विवरणमस्ति। स्यादित्यस्य संभावनायां लिङ् इति अस्ति। तत्र लिङ्लकारः अस्ति। एतद् वाक्यम् एकवारं पठामः, तदनन्तरम् अहम् एतस्य विवरणं करिष्यामि। तस्याः एव विषयभूते भवने कर्तृदौर्लभ्य प्रयुक्तं दौर्लभ्यं द्योतयन् अपिशब्दः स्यात् इत्यनेन संबध्यते इति अस्ति। तस्याः एव इत्युक्ते संभावनायां लिङ् इति अस्ति। अत्र स्यात् इति पदं लिङ्लकारः। कस्मिन् अर्थे लिङ्लकारः? संभावनार्थे लिङ्लकारः। अत्र संभावनार्थे लिङ्लकारः। तर्हि संभावनायाः एव विषयभूते भवने कर्तृदौर्लभ्य प्रयुक्तम्, अर्थात् तत्र
कर्ता यदस्ति तत् कर्ता किमस्ति तत्सर्वम् अहं वदामि। कर्तृदौर्लभ्यप्रयुक्तं दौर्लभ्यं द्योतयन् अपि शब्दः स्यात् इत्यनेन सम्बध्यते इति वाक्यं। तत्र किञ्चित् वयम् एतं वाक्यं वयं किञ्चित् पार्श्वे स्थापयामः। अहं किञ्चित् भिन्नरीत्या वयम् एतद् विषयं किञ्चित् पश्यामः। भवन्तः जानन्ति एकस्मिन् वाक्ये एकवाक्यं भवितव्यं चेत् एकस्मिन् वाक्ये किं किम् आवश्यकं भवति तत्र अहं किञ्चित् नोट् कृत्वा स्थापितवान् अस्मि। अहं भवतां पुरतः एतत् दर्शयामि। वाक्यमस्ति सर्पिषोऽपि स्यात् इति अस्ति, रैट्? सर्पिषोऽपि स्यात् इति वाक्यं। तर्हि अस्मिन् वाक्ये क्रियापदमस्ति स्यात् इति, रैट्? एतद् भवन्तः जानन्ति, क्लियर् अस्ति। अस्मिन् वाक्ये क्रियापदमस्ति स्यात्, स्यात् इति क्रियापदम्। तर्हि प्रश्नः अस्ति पुनः, यदि स्यात् इति क्रियापदमस्ति तर्हि अस्मिन् वाक्ये कर्ता कः इति विषयः। कर्ता कः भवति इति प्रश्नः अस्ति। तर्हि अत्र कर्तृकारकस्य लक्षणं किमस्ति? क्रियासम्बन्धित्वम् इति अस्ति खलु। कर्तृकारकं कर्तृकारकं भवति क्रियासम्बन्धेन कारकं भवति। क्रियासम्बद्धत्वं कारकम् इति वयं तत्पूर्वमेव दृष्टवन्तः। तर्हि क्रियासम्बन्धेन तत्र कः कर्ता भवितुमर्हति? अपि इत्यस्य स्यात् इत्यनेन सम्बन्धः। सर्पिषः तु नास्ति, तत्तु षष्ठी विभक्ति अस्ति, तस्य तु नास्ति। अपि इत्यस्य स्यात् इत्यनेन सम्बन्धः भवति। यदि अपि इत्यस्य स्यात् इत्यनेन सम्बन्धः भवति चेत् क्रियासम्बन्धेन अत्र किं भवति? अपि कर्ता भवति, रैट्? परन्तु अपि कथं कर्ता भवितुमर्हति इति पुनः प्रश्नः अस्ति। अपि इति किमस्ति? अव्ययमस्ति। अपि इति अव्ययमस्ति। अपि इति अव्ययमस्ति चेत् असत्त्ववाची अस्ति। अपि इति अव्ययं किमस्ति? सत्त्वप्रधानानि नामानि, है न? अनन्तरं भावप्रधानम् आख्यातम् इति अस्ति। अत्र तु एतद् अव्ययमस्ति। अव्ययमस्ति इति कृत्वा एतद् असत्त्वमस्ति, असत्त्ववाची अस्ति। असत्त्ववाची कथं कर्ता भवितुमर्हति इति प्रश्नः। असत्त्ववाची कथं भवितुमर्हति? तत्तु भवितुं न अर्हति। असत्त्ववाची कथं कर्ता भवति? न भवति। तर्हि सः द्वितीयः प्रश्नः। तर्हि प्रथमः प्रश्नः, अस्मिन् वाक्ये कर्ता कः? उत्तरं स्यात् अपि इति अस्ति। परन्तु क्रियासम्बन्धेन अपि कर्ता इति अभवत्, तदपि उक्तम् अस्माभिः। अपि इति अव्ययं, तर्हि कर्ता कथं भवति इति अपरः प्रश्नः। तर्हि तत्र एवमस्ति, तत्र अपि इत्यनेन वस्तुतः अपि इति अपि कर्ता अस्ति। अपि कर्ता अस्ति। कथं भवति कर्ता इत्युक्ते अप्रयुक्तस्य शब्दस्य अर्थः तत्र अस्ति। अपि इति अव्ययेन किं बोध्यते? कस्यचित् अप्रयुक्तस्य शब्दस्य अर्थः बोध्यते। अत्र अप्रयुक्तस्य शब्दस्य अर्थः बोध्यते। कस्य अप्रयुक्तस्य शब्दस्य? तत्र पश्यतु, तत्र सर्पिषः अभावः इति विषयः। अत्र विषयः कः अस्ति? सर्पिषः, घृतस्य अभावः। घृतस्य अभावः अस्ति अत्र। अतिशय दुर्लभता इति अस्ति खलु। यः भोजनकर्ता, भोक्ता यदा उपविशति तस्य परिवेषणं भवति। परिवेषणं भवति चेत् तस्य पर्याप्तमात्रं घृतं न प्राप्तं। पर्याप्तमात्रं घृतं न प्राप्तम्, अथवा घृतपरिवेषणम् उपहासात्मकम् अभवत्। तत्र अल्पमात्रं घृतं स्यात्, तद् एवमेव ड्रर् इति तत्र परिवेषणं कृत्वा गच्छति। यदा अस्माकं केरळेषु यदा भोजनकाले यदा ये प्रोफेशनल् एतद् किं वदति सर्विङ्ग् कुर्वन्तः परिवेषकाः भवन्ति, ते काकाः इव भवन्ति। ते एकदा दृश्यते, पुनः ते अनन्तरं पङ्क्तेः अन्ते पश्यन्ति। तर्हि तादृशपरिवेषणं भवति। तत्र ये भोजनप्रियाः मत्सदृशाः भवन्ति, अस्माद्गृहाणां तु तत् प्राप्नोति तादृशं। पुनः आहूय कारणीयं भवति।
तर्हि एतादृशस्य कस्यचित् भोजनप्रियस्य वाक्यमस्ति एतत्। अरे मम पर्याप्तमात्रं घृतं न प्राप्तम् इति तस्य आशयः। तर्हि सर्पिषः अभावः अत्र विषयः, अथवा सर्पिषः दुर्लभता शब्दः अत्र अस्ति। वस्तुतः सः शब्दः अत्र अप्रयुक्तः अस्ति, ज्ञातं खलु? अर्थात् दुर्लभता शब्दः अत्र अप्रयुक्तः, परन्तु तस्य अर्थः अस्ति। अपि इत्यनेन किं भवति? अप्रयुक्तस्य शब्दस्य अर्थः अत्र अपि इत्यनेन भवति। सर्पिषः अभावः अथवा दुर्लभता शब्दः अत्र अप्रयुक्तः, राइट? तर्हि अप्रयुक्तः शब्दः कः अस्ति? दुर्लभता इति अप्रयुक्तः शब्दः। अप्रयुक्तस्य पदस्य अर्थः अपि इत्यनेन बोध्यते। अर्थः किमस्ति? दुर्लभता शब्दः अप्रयुक्तः, तस्य अर्थः नाम अभावः, अत्यन्तं दौर्लभ्यं। दुर्लभता शब्दस्य अर्थः नाम दौर्लभ्यम् इति अस्ति खलु? दुर्लभता इति शब्दः, तस्य अर्थः दौर्लभ्यं। दौर्लभ्यम् इति अर्थः, दौर्लभ्यम् इति अर्थः अपि इत्यनेन बोध्यते। अपि इत्यनेन बोध्यते। तर्हि एवम् अपि कर्ता भवति इति तत्र विषयः। तर्हि पश्यतु, तस्य अर्थः अपि दौर्लभ्यम् अपि इत्यनेन द्योत्यते। पश्यतु, दुर्लभता शब्दः अप्रयुक्तः, तस्य दुर्लभता शब्दस्य अर्थः दौर्लभ्यम् अपि इत्यनेन द्योत्यते इति वाक्यस्य समन्वयः। तर्हि पुनः एकवारं भवन्तः पश्यन्तु, एतत् किञ्चित् ध्यानेन शृण्वन्तु। केवलम् एकवाक्येन वक्तुं शक्यते, परन्तु तथा न। सर्पिषोऽपि स्यात्, क्रिया स्यात् इति अस्ति, कर्ता कः? अपि, क्रियासम्बन्धेन अपि इति कर्ता। अपि इति अव्ययम् अस्ति खलु, तर्हि कर्ता कथं भवितुमर्हति इति प्रश्नः। उत्तरम् अपि अप्रयुक्तशब्दस्य अर्थः अस्ति तत्र अपि इत्यनेन। इत्युक्ते कम् अर्थं बोधयति? सर्पिषः अभावः इति दुर्लभता शब्दः अत्र अप्रयुक्तः, तर्हि तस्य अर्थः दौर्लभ्यं। दुर्लभता इति शब्दः न प्रयुक्तः, तस्य अर्थः दौर्लभ्यम् अपि इत्यनेन बोध्यते। तर्हि अपि शब्देन, इदानीं समन्वयं कुर्मः। अपि शब्देन अप्रयुक्तस्य शब्दस्य, कस्य शब्दस्य? अप्रयुक्तस्य दौर्लभ्यम् इति शब्दस्य, अप्रयुक्तस्य दौर्लभ्यम् इति शब्दस्य अर्थस्य द्योतनं भवति। तस्मात् सः कर्ता भवति। तस्मात् सः कर्ता भवति। अप्रयुक्तस्य शब्दस्य इति मया लिखितमस्ति अत्र। कस्य अप्रयुक्तस्य शब्दस्य इति पुनः विषयः अस्ति। कस्य अप्रयुक्तस्य शब्दस्य? सर्पिषः बिन्दोः इति अर्थः। सर्पिषः बिन्दुमात्रस्य। तत्र किमस्ति? सर्पिषोऽपि स्यात् इत्युक्ते बिन्दुमात्रं घृतमपि अस्ति, बिन्दुमात्रं घृतमस्ति इति अर्थः। इत्युक्ते तत्र कस्य शब्दस्य, इदानीं पुनः अपि अग्रे गच्छामः। दौर्लभ्यं नाम तत्र पुनः तस्य एवम् अर्थः भवति, सर्पिषः बिन्दोः इति। सर्पिषः इति अस्ति तत्र, परन्तु बिन्दोः इति नास्ति वाक्ये। तादृश दौर्लभ्यं वाक्ये नास्ति। बिन्दोः इति प्रयोगः शब्दः तत्र वाक्ये नास्ति, अप्रयुक्तः शब्दः सः। तर्हि अप्रयुक्तः शब्दः कः? बिन्दुशब्दस्य अर्थस्य द्योतकता अपि इत्यनेन। इदानीम् अन्ततो गत्वा अस्माकं पायिण्ट् आगतं। किमस्ति? बिन्दुशब्दः तत्र सर्पिषः अपि स्यात् इति वाक्ये न उक्तः, न प्रयुक्तः, परन्तु तस्य बिन्दुशब्दस्य अर्थस्य द्योतकता अभिशब्देन अपि इत्यनेन भवति इति तत्र पदार्थत्वं। सर्पिषः बिन्दुशब्दस्य अर्थस्य द्योतकता अपि इत्यनेन भवति। तर्हि प्रथमप्रश्नः एतस्मिन् वाक्ये बिन्दु इति तस्य एतदेव मनसि निधाय, एतान् अंशान् मनसि निधाय आचार्यः एतद् वाक्यम् उक्तवान्। अत्र पश्यतु, संभावनायां लिङ् इति वाक्यमस्ति।
तत्र पश्यतु, तत्र तस्या एव विषयभूते भवने इति, अर्थात् तत्र तस्याः एव संभावना एव सत्तायाः एव विषयभू सत्ता अस्ति खलु, अस्तित्वम् अर्थात् घृतस्य अस्तित्वं भवनं तत्र यत्किमपि अस्ति तस्मिन् विषये विषयभूते तत्र कर्तृदौर्लभ्यप्रयुक्तं दौर्लभ्यं, कर्तृदौर्लभ्यप्रयुक्तं, कर्तृदौर्लभ्यप्रयुक्तम् इत्युक्ते सः सर्पिषः बिन्दुः, सर्पिषः बिन्दुः, तेन यद् दौर्लभ्यम् अर्थात् तत्र यद् दौर्लभ्यमस्ति तत्र दौर्लभ्यं द्योतयति, कर्तृदौर्लभ्यप्रयुक्तं, कर्तृदौर्लभ्यप्रयुक्तं दौर्लभ्यम् अर्थात् अप्रयुक्तः शब्दः दुर्लभता, तस्य तस्य दुर्लभतायाः कृते दुर्लभता इति शब्दः, तस्य अर्थः दौर्लभ्यं, तद् दौर्लभ्यं द्योतयत् अर्थात् शब्दस्य प्रयोगेण विना, शब्दस्य प्रयोगेण विना अथवा पदस्य प्रयोगेण विना दौर्लभ्यं द्योतयन् अपि शब्दः स्यादित्यनेन कर्तृरूपेण सम्पद्यते, तत्र कर्तृरूपेण सम्पद्यते। तत्र कथं सम्बन्धः? अभिशब्दस्य केन सह सम्बन्धः? क्रिया स्यादित्यनेन सह सम्बन्धः। तर्हि कथं सम्बन्धः भवति? तत्र दौर्लभ्यं द्योतयन् अभिशब्दः स्यादित्यनेन सम्पद्यते इत्यर्थः। तर्हि अत्र अप्रयुक्तस्य शब्दस्य अर्थस्य बोधनं केन शब्देन भवति? अपि इत्यनेन भवति। तर्हि कस्य शब्दस्य बोधनं भवति? एकं तु सर्पिषः बिन्दुमात्रस्य, बिन्दु इत्यस्य बोधनं भवति। अन्यथा वयं किञ्चित् इतोपि वदामः चेत् सर्पिषः अतिशय दुर्लभतां तत्र दर्शयति इत्यर्थः, अतिशय दुर्लभतां तत्र दर्शयति इत्यर्थः। उभयमपि कर्तुं शक्यते। अतिशय दुर्लभता एव खलु सर्पिषः बिन्दुमात्रम् इत्युक्ते तत्र अतिशय दुर्लभतामेव दर्शयति, तत्र अतिशय दुर्लभतामेव दर्शयति इति। तर्हि एवं तस्य वाक्यस्य समन्वयः करणीयः इति अस्ति। तर्हि पुनरपि एकवारं पश्यामः। तेन एतद् वाक्यं तस्याः एव विषयभूते भवने, तत्र घृतस्य विषयभूते भवने कर्तृदौर्लभ्यप्रयुक्तं दौर्लभ्यम् अर्थात् कर्तृदौर्लभ्यम् अर्थात् तत्र घृतस्य सर्पिषः बिन्दोः दौर्लभ्यप्रयुक्तं दौर्लभ्यं, तत्र दौर्लभ्यं द्योतयन् तत्र अपि शब्दः स्यादित्यनेन सह सम्बध्यते इति तत्र प्रथमवाक्यस्य विवरणं। तर्हि अहं पश्यामि भवतां क्षम्यताम्, एतानि वाक्यानि भवन्तः किञ्चित् नोट् कृत्वा स्थापयन्ति तर्हि भवते किञ्चित् तद् अवगमनाय सरलं भवति इति मम चिन्तनं। तत्र एतानि वाक्यानि सर्पिष् क्रिया स्यात्। इदानीं पुनः विवरणं न करिष्यामि। क्रियासम्बन्धेन अपि इति कर्ता, अपि इत्यस्य अपि इति अव्ययं, तर्हि कथं कर्ता भवति? अपि इति अप्रयुक्तशब्दस्य अर्थः, सर्पिषः अभावः, दुर्लभता शब्दः अप्रयुक्तः, तत्र तस्य अर्थः दौर्लभ्यम्, अपि इत्यनेन द्योत्यते। अभिशब्देन अप्रयुक्तस्य शब्दस्य अर्थस्य द्योतनं भवति, सः कर्ता भवति। कस्य अप्रयुक्तशब्दस्य? सर्पिषः बिन्दोः इति। बिन्दुशब्दस्य अत्र अपि इत्यनेन सर्पिषः बिन्दोः इति तत्र द्योतकता भवति अपि इत्यनेन। एतावत् तस्य विवरणमस्ति। तर्हि पुनः अग्रे इदानीं वयं पश्यामः। एषः प्रश्नः समाप्तः, एतस्य विवरणं समाप्तम्। इदानीं द्वितीयः प्रश्नः अस्ति। इदानीम् अपरः प्रश्नः नाम अपिशब्दस्य कर्मप्रवचनीयसंज्ञा अस्ति। रैट्? अपिशब्दस्य कर्मप्रवचनीयसंज्ञा अस्ति। तर्हि कर्मप्रवचनीयसंज्ञा अस्ति चेत् तत्र अपिशब्दः कुत्र दृश्यते? सर्पिषः इत्यस्य समीपं दृश्यते। सर्पिषः इति पदस्य समीपं दृश्यते कः शब्दः? अपि इति शब्दः। अपिशब्दस्य का संज्ञा? कर्मप्रवचनीयसंज्ञा अस्ति। कर्मप्रवचनीयसंज्ञा अस्ति चेत् तत्र योगः अस्ति यदा सर्पिषः इत्यनेन इव दृश्यते। सर्पिष् इति शब्दस्य, सर्पिष् इति तत्र शब्दः अस्ति, तेन सह समीपे अस्ति। तर्हि किमर्थं तत्र द्वितीया विभक्ति नास्ति? तत्र तु षष्ठी विभक्ति अस्ति।
इति एकः प्रश्नः अस्ति। तत्र सर्पिषः इति किमर्थं षष्ठी? वयम् इदानीं पर्यन्तं किम् उक्तवन्तः? कर्मप्रयोजनीययुक्ते द्वितीया इति उक्तवन्तः। तर्हि अत्र तु द्वितीया न दृश्यते, अत्र तु षष्ठी दृश्यते। तर्हि किमर्थम् अत्र षष्ठी, किमर्थं द्वितीया न इति भवतां पुरतः अपरः इदानीम् अस्माकं द्वितीयं यदा यदा द्वितीया समस्या एवमस्ति। तर्हि एषः अपरः एकः यक्षप्रश्नः। प्रथमप्रश्नः अपिशब्दस्य कथं कर्तृत्वम् इति विषयः आसीत्। अपिशब्दस्य कर्तृत्वं कथं प्राप्नोति इति तत्तु वयं कथंचित् कृतवन्तः। सर्पिषः बिन्दुः इति तत्र कर्ता, अपि इत्यनेन बिन्दु अप्रयुक्तस्य बिन्दु इत्यस्य तत्र प्रयोगः कृतः। तर्हि द्वितीयः यक्षप्रश्नः कर्मप्रयोजनीययुक्ते द्वितीया इति नियमानुसारम् अत्र सर्पिष् इति शब्दात् द्वितीया विभक्तिः तु भवितव्या खलु। तर्हि किमर्थं नास्ति इति द्वितीयः प्रश्नः। एतस्य प्रश्नस्य उत्तरं श्वः प्रातःकाले। शान्तिमन्त्रेण अलं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः। तर्हि मम